इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् शंखभृन् नंदकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। शंखभृत् शंखं बिभर्ति इति शंखभृत् शमधातोः ख प्रत्यये शंखः इति शब्दः भगवतः हस्ते यदा चतुर्बाहुः विष्णुः चित्रीक्रियते तत्र पुराणादिप्रसिद्ध्या एकस्मिन् हस्ते शंखः पाञ्चजन्याख्यः शंखः वर्तते इति तथा च पाञ्चजन्याख्यं तं शंखं बिभर्ति इति शंखभृत् इति भृञ्धातोः पिप्रत्ययं कृत्वा इदं रूपं निष्पाद्यम् शंखभृते नमः। एवं नंदकी इति नंदकाख्यः असिः अस्य वर्तते इति नंदकी असिः खड्गः अस्य वर्तते भगवतः। यदा आयुधानि वर्ण्यन्ते तदानीं नंदकी नंदकः इति खड्गः प्रदर्श्यते इति नंदकी नंदकशब्दात् इनि प्रत्ययं कृत्वा नंदकी इति शब्दः क्रियते मत्वर्थे नंदकिने नमः। एवं चक्री चक्रम् अस्य अस्ति इति चक्री चक्रं च सुदर्शनचक्रं प्रसिद्धं तद्भगवतः हस्ते वर्तते इति भगवान् चक्री इति स्तूयते मत्वर्थे इनि प्रत्ययः चक्रिणे नमः। एवं शार्ङ्गधन्वा शार्ङ्गं नाम धनुः अस्य वर्तते इति शार्ङ्गधन्वा इति अनङ् प्रत्ययः अनङ् आदेशः समासान्तः अनङ् आदेशः अनङ् इति आदेशो भवति तथा च शार्ङ्गधन्वा इति रूपं लभ्यते। शार्ङ्गधन्वने नमः। गदाधरः गदायाः धरः गदाधरः धृञ्धातोः अच् प्रत्यये धरः इति शब्दः गदधातोः अच् प्रत्यये गदा इति स्त्रीलिङ्गप्रत्यये स्त्रीप्रत्यये च कृते गदा इति शब्दः गदायाः धरः गदाधरः गदाधराय नमः। रथाङ्गपाणि रथाङ्गम् इत्यत्र रथाङ्गशब्दस्य पुनः चक्रम् इत्यर्थः रमधातोः कथन् प्रत्यये रथशब्दः भवति अङ्गधातोः अच् प्रत्यये अङ्गम् इति शब्दो भवति रथाङ्गम् इति शब्देन चक्रम् उच्यते। तर्हि रथाङ्गं पाणौ यस्य सः रथाङ्गपाणिः इत्येव विग्रहो वक्तव्यः। तर्हि पूर्वं चक्री इत्युक्तं तत्र सुदर्शनचक्रं भगवतः हस्ते वर्तते इत्यभिप्रायेण शब्दः आगतः पुनः तस्मिन्नेव अर्थे शब्दान्तरम् इति स्वीकर्तव्यम् अथवा उभयोर्मध्ये एकत्र मनस्तत्त्वात्मकं चक्रम् इति स्वीकृत्य व्याख्यानान्तरं कर्तव्यम् अत्र वा कर्तव्यम् इति व्याख्याकाराः वदन्ति। रथाङ्गपाणिः रथाङ्गं पाणौ यस्य सः रथाङ्गपाणिः पाणिः हस्तः रथाङ्गपाणये नमः। अक्षोभ्यः क्षुभधातोः यत् प्रत्यये क्षोभ्यः इति रूपं भवति क्षोभयोग्यः इति अर्थो लभ्यते। तथा न भवति अयं भगवान् इत्यभिप्रायेण नञ्समासं कृत्वा न क्षोभ्यः अक्षोभ्यः इति कर्तव्यं। केनापि निमित्तेन भगवान् क्षोभयितुं न शक्यते निर्विकारस्वरूपत्वात् इत्यभिप्रायेण अक्षोभ्यः इति शब्दः अक्षोभ्याय नमः। अन्ते सर्वप्रहरणायुधः अन्तिमं नाम प्रहरणशब्देन प्रहरणसाधनानि अत्र उच्यन्ते। सर्वाणि प्रहरणानि सर्वप्रहरणानि प्रपूर्वकात् हृधातोः करणे ल्युट् प्रत्यये प्रहरणम् इति शब्दः प्रहरणक्रियां प्रति साधनं तत्र विवक्षितम् अत एव करणे ल्युट् प्रत्ययः कृतः। सर्वाणि प्रहरणसाधनानि सर्वप्रहरणानि इति एवं रीत्या अर्थो लभ्यते। कानिचित् प्रहरणसाधनानि आयुधानि पूर्वं निर्दिष्टानि तदपेक्षया अन्यान्यपि यानि आयुधानि अत्र योजनीयानि तेषां सर्वेषां संग्रहो भवतु इत्येतदर्थं सामान्यशब्दः अयं प्रयुक्तः। चक्र गदाद्यपेक्षया अन्येपि ये यानि प्रहरणसाधनानि लोकरक्षणार्थं भगवतः कल्प्यन्ते तानि सर्वाण्यत्र गृह्यन्ताम्
इत्यभिप्रायेण सर्वप्रहरणायुधः इत्येवं प्रहरणसाधनानि सर्वाणि प्रहरणसाधनानि आयुधानि अस्य वर्तन्ते भगवतः इति स भगवान् सर्वप्रहरणायुधः इत्येवं कीर्त्यते। सर्वप्रहरणायुधाय नमः इति अन्ते सर्वप्रहरणायुधः इति वचनं स्तोत्रस्य अन्ते स्थापितं। तत्तु सत्यसङ्कल्पत्वेन भगवतः सर्वेश्वरत्वं दर्शयितुं श्लोकं समाप्य सर्वप्रहरणायुध ओं नमः इति पठ्यते। तत्तु स्तोत्रपरिसमाप्तिं सूचयितुम् आवृत्तिः स्तोत्रपरिसमाप्तिसूचनाय सूचकतया उपयुज्यते। ओं नमः इत्यत्र ओङ्कारः प्रणवः मङ्गलार्थे अन्ते प्रयुज्यते। नमः शब्दस्तु पूजार्थं प्रयुज्यते। इत्थं सप्तोत्तरशतश्लोकैः उपनिबद्धं सहस्रनामघटितं भगवतः स्तोत्रं सहस्रनामस्तोत्रमिदम् अत्र सम्पूर्णं भवति। श्रीगुरुभ्यो नमः। ओं तत्सत्।